अथाष्टाध्यायी अथ प्रथमाध्यायस्य तृतीयः पादः भूवादयो धातवः उपदेशे जनुनासिक इत् हलन्त्यं न विभक्तौ तुस्माः आदिर्यि टुडवः शः प्रत्ययस्य छुटु लशक्वतद्धिते तस्य लोपः यथा संख्यमनुदेशः समानां स्वरितेनाधिकारः अनुदात्तङ्गित आत्मनेपदं भावकर्मणोः कर्तरिकर्म व्यतिहारे न गतिहिंसार्थेभ्यः इतरेतरान्योन्योपपदाच्च निर्विशः परिव्यवेभ्यः क्रियः विपराभ्यां जेः आङ्गो दोनास्य विहरणे क्रीडोनुसंपरिभ्यश्च समप्रविभ्यः स्थः प्रकाशनस्थेयाख्ययोश्च उदोनूर्ध्वकर्मणि उपान्मन्त्रकरणे अकर्मकाच्च उद्विभ्यां तपः आङ्गो यमहनः समो गम्यरिच्छिभ्यां निसमुपविभ्यो वः स्पर्धायामाङ्गः गन्धना वक्षेपण सेवन साहसिक्य प्रतियत्न प्रकथनोपयोगेषु क्रियः अधेः प्रसहने वेः शब्दकर्मणः अकर्मकाच्च सम्माननोद् संजनाचार्य करणज्ञान पृथ्वीगणन ययेषुनीयः कर्तृस्थे चाशरीरे कर्मणि वृत्तिसर्गतायनेषु क्रमः उपपराभ्याम् आङ्ग उद्गमने वेः पादविहरणे प्रोपाभ्यां समर्थाभ्याम् अनुपसर्गाद्वा अपह्नवेज्यः अकर्मकाच्च सम्प्रतिभ्यामनाद्याने हासनोप संभाषा ज्ञानयत्न विमत्युप मन्त्रणेषु वदः यक्तवाचां समुच्चारणे अनोरकर्मकात् विभाषा विप्रलापे अवाग्रहः समः प्रतिज्ञाने उदश्चरः सकर्मकात् समस्तृतीयायुक्तात् दानश्च सा छेच्छतुर्थ्यर्थे उपाद्यमः स्वकरणे ज्याश्रुस्मृदृशां सनः नानोर्ज्यः प्रत्याङ्भ्यां श्रुवः शदेः शितः म्रियतेर्लुङ्लिङ्गोश्च पूर्ववत्सनः आम्प्रत्ययवत् क्रियोनुप्रयोगस्य रूपाभ्यां युजेरयज्यपात्रेषु समः क्ष्णुवः भुजो नवने नेरनौ यत्कर्मणौ चेत्सकर्ता नाध्याने भीष्म्योर्हेतुभये गृधिवंश्योः प्रलम्भने लियः सम्माननशालीनी करणयोश्च मिथ्योपपदात् क्रियोऽभ्यासे स्वरितयितः कर्तृभिप्राये क्रियाफले अपाद्वदः ऋचश्च समुदाङ्घ्यो यमो ग्रन्थे अनुपसर्गाद्यः विभाषोपपदेन प्रतीयमाने शेषात् कर्तरि परस्मैपदम् अनुपराभ्यां क्रियः अधिप्रभृतिभ्यः क्षिपः प्राद्वहः परेर्मृषः व्याङ्परिभ्यो रमः उपाच्च विभाषा कर्मकात् बुधयुधनशजने प्रदुसृभ्योनेः निगरणचलनार्थेभ्यश्च अनावकर्म काच्चित्तवत् कर्तृकात् न पादम्यां यमां यस परि मुहरुचि नृति वद वसः वाक्यशः दिभ्यो लुङ्गि मृद्भ्यः स्यसनोः लुटिचक्लिपः इति प्रथमाध्यायस्य तृतीयः पादः।